My name is Adya Kothari. My father's name is Sanjay Kothari and my mother's name is Geetu Maheshwari. And my teacher's name is Purnima Ma'am. Today I'm going to recite ninth chapter. Om Shri Krishnaya Paramatmane Namaha Atha Navamodhyayah Rajavidya Rajaguhya Yoga Shri Bhagavan Idam State Guhyatamam Pravakshyami Nasuyave Jnana Vijnana Sahitam Yajñatva Moksha Seshubha राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुम् अव्ययम् अश्रदधाना पुरुषाः धर्मस्यास्य परन्तप प्राप्य मां निवर्तन्ते मृत्युसंसारवत्मनि मया ततमिदं सर्वं जगतः व्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेषु वस्तुतः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थः ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमः तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिका कल्पक्षये पुनस्तानि कल्पादो विसृजाम्यहं प्रकृतिं स्वामवष्टाभ्यां विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वश न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचर हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरं मोघाशामोघकर्माणः मोघज्ञानाविचेतसः राक्षसीं आसुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्था दैवीं प्रकृतिमाश्रिताः भजन्तनन्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्त उपासते ज्ञानयज्ञेन यजन्तो श्रद्धया ज्ञानयज्ञेन चाप्यन्ये यजन्ते श्रद्धयान्विताः एकत्वे ज्ञानयज्ञेन चाप्यन्ये यजन्तो श्रद्धयान्विताः एकत्वेन पृथक्त्वे बहुधा विश्वतोमुखम् अहं हि सर्वयज्ञानाम् अहं क्रतुरहं यज्ञः भोक्ता च प्रभुरेव च न तु मामभिजानन्ति न तत्त्वेनातश्रवन्ति ते यान्ति No, देवव्रता Nana. Wait, Adya. Aham kraturaham yajnah svadha. मौषधं मन्त्रोऽहमहमेवाज्यमहमग्निरहमुतं पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः रुक्षाम यजुरेव च गतिर्भर्तप्रभुः साक्षी निवासः शरणः सुरतप्रभवः प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहमहं वर्षं निगृह्णाम्य सृजामि च अमृतं चैव मृत्युश्च सदतच्चाहम् अर्जुन त्रैविद्या मां सोमपापूतपापाः अग्नेरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यादिविदेव भोग ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मत्तलोकं विशन्ति एवं त्रैधर्ममनुप्रपन्नाः गतागतं कामकामा लभन्ते अनन्या चिन्तयन्तो माम् ये जना पर्युपासते नित्या अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् एप्यन्न देवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्ते विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्रवन्ति ते यान्ति देवव्रता देवा पितरो यान्ति पितृव्रताः भूतानि यान्ति भूतेज्य यान्ति माघजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छत् तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पण शुभाशुभफलैरेव मोक्षे सा कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मेद्येष्वस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम्
अपि चेत् सुधुराचारः भजते मामनन्यभाक् साधुरेव समन्तव्य सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निर्गच्छति कौन्तेय प्रतिजानीहि न मे भक्ति प्रयच्छति मां पार्थव्यपाश्रित्य एपि स्युः पापयोनयः श्रियो वैश्यास्तथा शूद्राः एपि यान्ति परां गतिं किं पुनः ब्राह्मणा पुण्याः भक्ता राजश्रयस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तः मध्याजी मां नमस्कुरु मामे वश्यसि युक्त्वा एवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्या योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। ज्ञानयज्ञेन चाप्यन्ये ज्ञानयज्ञेन चाप्यन्ये यजन्तो तो श्रद्धा यजन्तो यजन्तो मामुपासते यजन्तो मामुपासते एकत्वेन पृथक्त्वेन తర్వాత बहुधा विश्व ఓకే వెయిట్ అమ్మా ఓకే రిమైనింగ్ లైన్స్ ఆర్ కరెక్ట్ ఓన్లీ యజంతో మాం ఉపాసతే యు ఆర్ కన్ఫ్యూజ్డ్ విత్ అదర్ వన్ యాంతి దేవ టెల్ మీ यान्ति देवव्रता देवा यान्ति पितृव्रत भूतानि పిత్రోన్ यान्ति యాంతి గో స్లోలీ ఓకే గో స్లోలీ అండ్ సేమ్ పిత్రోన్ యాంతి पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्याः याति माधजिनोऽपि मां యాంతి యాంతి సే అగైన్ లాస్ట్ లైన్ భూతాని యాంతి భూతేజ్యాః యాంతి भूतानि यान्ति भूतेज्याः यान्ति माधजिनोऽपि मां మధ్యాజినోపి మమ్ ఓకే దట్ వర్డ్ యు ఆర్ మిస్సింగ్ ఓకే 26 ఆల్సో పత్రం పుష్పం पत्रं पुष्पं फलं तोयं यो मे भक्ति प्रयच्छति तदहं భక్త్యా भक्तिपरतः ప్రయచ్చతి నాన్న భక్త్యా ప్రయచ్చతి ఓకే దెన్ సమోహం సర్వభూతేషు समोऽहं सर्वभूतेषु न मे देशोऽस्ति न प्रिय ये भजन्ति तु मां भक्त्या मयिते तेषु चाप्यहम् గుడ్ వెరీ గుడ్ యు ఆర్ రషింగ్ సో బికాస్ ఆఫ్ దట్ యు ఆర్ మిస్సింగ్ సమ్ లెటర్స్ మాం హి పార్థ मामि पार्थव्यपाश्रित्य एपि स्युः पापयोनयः స్త్రియో स्त्रियो वैश्यास्तथा शूद्राः एपि यान्ति परां गतिं किं తేపి నాన్న అక్కడ దేర్ తేపి ఇట్స్ తేపి తే ఈస్ एपि మిస్సింగ్ కరెక్ట్ వెరీ గుడ్ దట్స్ ఇట్ ఫర్ నౌ వెయిట్ అంటిల్ రికార్డింగ్ స్టాప్